जावा मध्ये non स्टेटिक ब्लॉक विषये विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम् पाठेऽस्मिन् वयम् non स्टेटिक ब्लॉक विषयम् कदा non स्टेटिक ब्लॉक एक्सिक्यूट् भवतीति non स्टेटिक ब्लॉक अस्य सुलभोदाहरणम् कन्स्ट्रक्टर किमर्थम् अवश्यमिति च पश्यामः वयमत्र उबुन्तु वर्जन 1110 जावा डेवलपमेंट एन्वायरन्मेन्ट् 1.6 अपि च एक्लिप्स 370 इतीमानि उपयुञ्ज्महे पाठमिदमनुसर्तुं भवद्भिः जावा मध्ये एक्लिप्स उपयुज्य कन्स्ट्रक्टर रचना ज्ञातव्या न चेत् तत्सम्बद्धपाठार्थम् अधो निर्दिष्टजालपुटं पश्यन्तु www.spoken tutorial.org वयमधुना किं नाम non स्टेटिक ब्लॉक इति पश्यामः कर्ली ब्रेकेट मध्यस्थानि कोड्स् non स्टेटिक ब्लॉक इति कथ्यन्ते वयमत्र तस्य सिंटैक्स पश्यामः non स्टेटिक ब्लॉक कदा एक्सिक्यूट् सम्भवति रचितस्य प्रत्येकस्य ऑब्जेक्ट अर्थमपि non स्टेटिक ब्लॉक एक्सिक्यूट् सम्भवति इदं कन्स्ट्रक्टर इत्यस्य एक्सिक्यूशन पूर्वे एव एक्सिक्यूट् सम्भवति इदं क्लास अस्य इन्स्टेन्स् मेम्बर वेरिएबल इतीमानि इनिशियलाइज कर्तुं शक्नोति कस्यापि प्रकारस्य गणितक्रमम् अत्र एक्सिक्यूट् भवितुम् अर्हति वयमधुना एक्लिप्स मध्ये non स्टेटिक ब्लॉक उपयोगं कुर्मः अस्माकं कृते non स्टेटिक ब्लॉक इति क्लास सिद्धमस्ति अपि च A इति क्लास रचितवान् अस्मि प्रथमतः अहं क्लास A अस्यान्तः इन्ट् प्रकारकस्य वेरिएबल रचयामि अतः इन्ट् इति टङ्कयित्वा सेमिकोलन् नुदतु कर्ली ब्रेकेट मध्ये सिस्टम् डॉट आउट डॉट println इति टङ्कयित्वा ब्रेकेट मध्ये डबल कोट्स् अन्तः non स्टेटिक ब्लॉक of an instance of class A इति टङ्कयित्वा सेमिकोलन् नुदतु तदग्रे सिस्टम् डॉट आउट डॉट println इति टङ्कयित्वा ब्रेकेट मध्ये डबल कोट्स् अन्तः the value of A is plus A इति टङ्कयित्वा सेमिकोलन् नुदतु वयमधुना कन्स्ट्रक्टर एकं डिक्लेर् कुर्मः पब्लिक A इति टङ्कयित्वा पेरन्थिसिस् स्थापयतु कर्ली ब्रेकेट प्रारभ्य एंटर नुदतु तदनन्तरं सिस्टम् डॉट आउट डॉट println इति टङ्कयित्वा ब्रेकेट मध्ये डबल कोट्स् अन्तः कंस्ट्रक्टिंग ऑब्जेक्ट of type A इति टङ्कयित्वा सेमिकोलन् नुदतु तदनन्तरं सिस्टम् डॉट आउट डॉट println इति टङ्कयित्वा ब्रेकेट मध्ये डबल कोट्स् अन्तः the value of A is plus A इति टङ्कयित्वा सेमिकोलन् नुदतु अधुना सञ्चिकां रक्षतु अधुना एक्लिप्स मध्ये क्लास non स्टेटिक टेस्ट् अस्यान्तः क्लास A अस्य ऑब्जेक्ट एकं रचयाम A स्पेस् A1 समं न्यू स्पेस् A इति टङ्कयित्वा पेरन्थिसिस् स्थापयित्वा सेमिकोलन् नुदतु अग्रिमपङ्क्तौ वयं क्लास A अस्य ऑब्जेक्ट एकं रचयाम A स्पेस् A2 समं न्यू स्पेस् A इति टङ्कयित्वा पेरन्थिसिस् सेमिकोलन् च नुदतु अधुना सञ्चिकां रक्षयित्वा रन् करोतु तदर्थं Ctrl S अपि च Ctrl F11 च नुदतु वयम् अधो निर्दिष्टान् परिणामान् प्राप्नुमः प्रथमस्य ऑब्जेक्ट अस्य रचना यदा सम्भवति तदा non स्टेटिक ब्लॉक एक्सिक्यूट् भवति non स्टेटिक ब्लॉक of an instance of class A इति फलितं प्राप्नुमः इन्स्टेन्स् वेरिएबल A यदस्ति तत् 0 अस्मै इनिशियल् सम्भवति तदनन्तरमेव कन्स्ट्रक्टर एक्सिक्यूट् सम्भवति अतः कंस्ट्रक्टिंग ऑब्जेक्ट of type A इति फलितं च प्राप्नुमः
अत्र पुनः इन्स्टेन्स् वेरियेबल् a इतीदं 0 अस्मै इनिशियल् सम्भवति द्वितीयस्य ओब्जेक्ट् अस्य रचना यदा सम्भवति तदा पुनः नोन् स्टेटिक् ब्लॉक एक्सिक्यूट् सम्भवति इयं क्रिया पुनरावर्तयति वयम् एकस्मिन् क्लास् मध्ये बहूनि नोन् स्टेटिक् ब्लॉक इतीमानि प्राप्तुं शक्नुमः अस्यां प्रक्रियायां नोन् स्टेटिक् ब्लॉक इतीमानि क्लास् मध्ये यथा दृश्यन्ते तथैव एक्सिक्यूट् सम्भवति तदर्थं वयमधुना प्रयासं कुर्मः क्लास् A मध्ये प्रथमस्य ब्लॉक अस्यानन्तरम् अन्यदेकं ब्लॉक रचयाम तदर्थं कर्ली ब्रैकेट् मध्ये पुनरेकवारं सिस्टम् डोट् आउट डोट् प्रिंटल्न इति टङ्कयित्वा ब्रेकेट् मध्ये डबल कोट्स् अन्तः सेकेण्ड नोन् स्टेटिक् ब्लॉक ओफ अन् इन्स्टेन्स् ओफ क्लास A इति टङ्कयित्वा सेमिकोलन् नुदतु सिस्टम् डोट् आउट डोट् प्रिंटल्न इति टङ्कयित्वा ब्रेकेट् मध्ये डबल कोट्स् अन्तः द वेल्यू ओफ A इस् प्लस् A इति टङ्कयित्वा सेमिकोलन् नुदतु अधुना सञ्चिकां रक्षयित्वा रन् करोतु तदर्थं Ctrl S अपि च Ctrl F11 इमे नुदतु वयमेवं फलितं प्राप्नुमः फस्ट् ब्लॉक अस्य एक्सिक्यूट् सम्भवादनन्तरं सेकेण्ड् ब्लॉक इतीदं एक्सिक्यूट् सम्भवति तदनन्तरमेव कन्स्ट्रक्टर एक्सिक्यूट् सम्भवति अधुना भवन्तः कन्स्ट्रक्टर किमर्थम् आवश्यकम् इत्यवगतवन्तः अत्र डिफॉल्ट् कन्स्ट्रक्टर अस्य आवश्यकता नास्ति किन्तु नोन् स्टेटिक् ब्लॉक इतीदं पैरामीटराइज्ड कर्तुं न शक्यते ऑब्जेक्ट्स् तु बाह्यमूल्यं न प्राप्नुवन्ति अतः नोन् स्टेटिक् ब्लॉक्स् कन्स्ट्रक्टर अस्य पर्यायः न संक्षेपतः वयमस्मिन् पाठे नोन् स्टेटिक् ब्लॉक अपि च अस्य कार्यविधानं च ज्ञातवन्तः स्वावलोकनार्थं B इति क्लास् रचयतु पाठोक्तवत् नोन् स्टेटिक् ब्लॉक तथा एकं कन्स्ट्रक्टर च रचयतु क्लास B अस्य ऑब्जेक्ट् एकं पूर्वरचिते क्लास नोन् स्टेटिक् टेस्ट् इत्याख्ये क्लास् मध्ये रचयतु फलितं परिशीलयतु स्पोकन ट्युटोरियल प्रोजेक्ट विषये इतोप्यधिकं ज्ञातुं कृपया अधोविद्यमानं वीडियो पश्यन्तु http://spokentutorial.org/what is a spoken tutorial एतत् स्पोकन ट्युटोरियल प्रोजेक्ट इत्यस्य सारांशं दर्शयति यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन ट्युटोरियल टीम पाठमिममुपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम् स्पोकन ट्युटोरियल प्रोजेक्ट टॉक टू a टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रियसाक्षरता मिशन इति संस्था ICT MHRD भारतसर्वकार इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु वयं पाठस्यान्तं प्राप्तवन्तः अनुवादकः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपट्टणम् धन्यवादाः